शांति भवतु सर्वारिष्ट शांति भवतु श्रीमन्महागणपतये नमः हरि ओम नमो गणपतये नमः उद्योगिनी सरोति निरहर समदये आसां भुजां वैवरां दरिद्रं गजास्तं रत्नाम्बरं सकलदुःखहरं गणेशं ध्याये प्रसन्नवदना वरदाभिरामं विशेषं मानवं दंडपाणि भैरवं वन्दे काशी गुहां गंगा भवानी मणिकर्णिकां गंगणपते नमः यजमान यज्ञ कार्य सिद्ध्यर्थं ध्यानाधीनं पुष्पाञ्जलिं समर्पयामि नमः यज्ञ नारायणे नमः पादे उपाद्यं समर्पयामि नमः ओम वन्दनं समर्पयामि नमः अक्षर सर्वोपचारो हस्तं समर्पयामि नमः श्रीमन्नारायणे नमः ध्यानं अच्युतं नवरं ब्रह्मा देवावतरोहरे अवालालोचनं शम्भो भगवान् नारायणः चत्वार वीराय नमः पादे उपाद्यं समर्पयामि अस्तु अर्घ्यं युतिराज्ञं समर्पयामि सर्वोपचारो हस्तं समर्पयामि ओम यथा तत्त्वतो ब्रह्मा वेदशास्त्रो विशारदः तस्मिन् पुष्पे वैज्ञानिकं यज्ञकर्मं समारभते ओम नमो यं ब्रह्माय नमः पादानं समर्पयामि नमः गन्धं समर्पयामि नमः स्वां भोगनैवेद्यानं समर्पयामि नमः ज्ञानं यं ब्रह्मवेदान्तविदो वदन्ति तदं प्रधानं पुरुषं तथापि विश्वोपदेकारणि तस्मै नमो विघ्नविनाशनाय यं ब्रह्मवेदान्तविदो निस्तत्सने सुते वीरे सामगमपरिसरे गायन्त्यं सामया ज्ञानावसं तद्गतेन मनसं पश्यन्त्यं योगिनः यस्यां देवसुरसुरमा देवाय तस्मै नमो ध्यायादेवं पुष्पाञ्जलिं समर्पयामि नमः हरि ओम सर्वेभ्यो देवेभ्यो नमः हरि ओम श्रीमन्नारायणे नमः हरि ओम साओम श्रीनारायणं कराणं भगवान् प्रियमति भुवनाय श्रीनाथाय हरि भुवनाय वसुर्महमजानि गवरं प्रमजासि गवरं मागं गणपते नमः स्वाहा ओम नमः प्रसादसेवनं सुरितो आवासुभूतं कुमान् अस्याविष्टा सदस्य योनि मततस्यादिवं ब्रह्माय नमः स्वाहा ओम विष्णुचक्रवेदितानि धरे समूह सपाहुं सुरे विष्णवे नमः स्वाहा नमस्ते रुद्रमन्यः उतोतभवे नमो बाहुभ्यामुसते नमो याते रुद्रशिवात्मधूरसाप्रकाशने रुद्राय नमः स्वाहा ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्युदुःखीयमामृतातं स्वाहा हरि ओम नमो यथाकिष्ठेन रजसा वर्तमानो निवेशयन् कृतं कृतस्य तैलीनं सवितारथेनो देवो राजगुह्राणि पश्यन् सूर्याय नमः स्वाहा ओम देवा समनगुंसबुद्धं महते चन्द्राय महते ज्येष्ठाय दानराजेन्द्र श्रीन्द्राय इमं कुसे पुत्रं वसे विषये सोमो विराजो सोमो स्वाकं ब्राह्मणं धूम्राजा तन्वसे नमो स्वाहा ओम वेदे लक्ष्मी नवज्ञा भूराजे पार्श्वे नक्षत्राणि योगवसिन्यो जातं मायसन्निखाणां सर्वलोकं वैगाणं श्रीलक्ष्मी नमो स्वाहा ओम आपो इष्टामयो भूष्मामुदे ददातनो महिर्नाय शक्तिर्दमदभ्यो स्वाहा ओम देवपुगत्पति प्रतिज्ञां अयं पापावं गृहीतावं सुवन्ते ओमाय नमः स्वाहा ओम शिवनाय कविनो भवानि चरानि वेशने सारं सर्वसौप्रसां स्वाहा हरि ओम विष्णुधरा तमसि विष्णु सरस्वती विष्णु शिवसी विष्णु ध्रुवोसी वैष्णवमसि विष्णवे क्यां विष्णवे नमः स्वाहा इदं
सुविचक्रवेदि तानि ददे समुद्रसपागुप्तरेदि सर्वे नमः स्वाहा ॐ नमो बृहस्पते हरियो अर्घादुमदिभाति कर्तमञ्जरे सूर्यदक्षसप्रदानस्मासो गणं देहि चित्रं बृहस्पते नमः स्वाहा ॐ नमो अनाथरितुरूपं भ्रमाणं व्यतिवत्सभयं सोमं प्रजापतेरितेन सत्यमिन्द्रसावितानां शुक्रमन्तसा इन्द्रेषु विदं पयोयुक्तं मधुसूराय स्वाहा हरि ओम ॐ सनो देवी विष्णापो भवन्तु सीतये शय्यो नारविष्णुभवन्तु नमो शनिश्चाय नमो स्वाहा ॐ गया सचिष्टिया विता वित्सकाः भुवि वित्सदा वित्सका कया सचिष्टिया विता स्वाहा ॐ केतुं किरणवनकेतवे मरा अपाससे सोमुषु गुरुजाय नमो स्वाहा ॐ नमस्ते सर्वेभ्यो ये कीर्ते प्रताभिमानो ये अन्तरिक्षे ये दिवतेभ्यं सर्वेभ्यो नमो स्वाहा ॐ नमः सर्वे ब्रह्मज्ञानां प्रथमं प्रसादु श्रीमता सरिचो वेव आवो सुभुकम् उपमाम् अस्याभिष्टा सतस्य योनिमत तस्यामिव ब्रह्मणे नमः स्वाहा ॐ यदा वाणं प्रारणं कवचं वारणं भवेत् प्रत्येकोऽसु घातानां शान्तिर्वर्णः सौमिरस्तो पुष्टिरस्तो तुष्टिरस्तो विघ्नमस्तो अव्यत पापं रोगं शोकं कल्याणं तदुरे प्रतिहतमस्तु ॐ दुर्गाय ॐ जातवेदो सर्वामहोरात्रयतो यतो प्रसिद्धिर्हति वेदो सनो प्रसिद्धति दुर्गाणि विश्वावेव सिद्धुत्रात्याग्ने नमः स्वाहा स्वाहा हरि ॐ नमो ज्ञातो वामनो वागन्धर्व सप्तवी सतीनो स्वामयुजसे अस्मिन् जवदादुदु स्वाहा स्वाहा पावनं पितृपिबता वसा पावनं पिबतान्तरिक्षसा हविरसि स्वाहा ॐ दिशा प्रदिशो दिशा विदिशो अधिभ्यो दिगभ्यो नमः स्वाहा ॐ यावाङ्गकंसा मधुमतस्य स्वसिनां सुनुतावती तया यज्ञं विवीक्षतं स्वाहा धारणं कवचं वर्णं भवेत् दोषकातराणां शान्तिर्भवतु वारणः यत् पापं रोगं शोकम् अकल्याणं तदधूरे प्रतिहतमस्तु हरि ओं तातारमिन्द्रमवितारमिन्द्रभुं हवे हवे सोमं सूर्यमिन्द्राय हवामि शुक्रपुरोहितं इन्द्रागुं आज बीच मचाने थे इंद्राय नमः स्वाहा धनो अग्नितो देवापायुधि धनो रक्षव्यो तथा तु कस्यातनवे गवामस्य निवेशं रक्षमाणस्तवैव ते स्वाहा हरि ओं नमिषानं जगतस्तुपति धियं जिनमौषे भूमवे भूयं पूखानो यथा वेदसां सदविदे पायुधद सरस्वती नमः स्वाहा ॐ ब्राह्मणस्पते त्वमस्य यन्तं सूर्यस्य ओदीतनयो जन्तवो यदं भजद्वन्ति देवा विदहि देवासो विभुं ब्रह्मणे नमः स्वाहा ॐ विश्वकर्मा विश्वावदीनां तातारमिन्दावि कृष्णोरवतत्रै विशो समनस्यं पूर्वय प्रेगोदायता शतगुं स्वाहा हरि ॐ ॐ नमस्ते सर्वेभ्यो